अथ नामार्थनिरूपणम् आरभ्यते। नामार्थनिरूपणं तत्र वाचकशब्दः कः, जातिर्वा व्यक्तिर्वा इति संशयः सर्वत्र जायते। भाष्यादौ च प्रतिपादिताः। तत्र केषाञ्चित् मते जातिः वाचकशब्दः मीमांसकादीनां मते एवम्, अन्येषां मते तु व्यक्तिः वाचकः शब्दः इत्युच्यते। वैयाकरणानां मध्ये केषाञ्चित् पूर्वोक्तरीत्या जातिः वाचकः शब्दः तदुक्तं। तत्र आकृत्यभिधानात् वैगं वाजप्यायनः इति भाष्ये उक्तं। वाजप्यायनः वैयाकरणः, तस्य मते जातिः पदार्थः। पुनः व्याडिमते द्रव्यम् अथवा व्यक्तिः पदार्थः, द्रव्याभिधानं व्याडिः इत्युच्यते। एवं जातिपदार्थः व्यक्तिपदार्थः इति पक्षद्वयं वर्तते। वैयाकरणानां मध्ये एव पक्षद्वयं वर्तते। एवं स्थिते अत्र प्रथमं मीमांसकानां मतमुक्त्वा जातिः पदार्थः इति मतम् उक्त्वा वैयाकरणैः तस्य निषेधः क्रियते। तत्र मीमांसकानां मतम् एवम्। अत्र मीमांसकाः अत्र नामार्थ विषये मीमांसकाः एवं वदन्ति। शब्दानां जातौ शक्तिर्लाघवात् व्यक्तीनाम् आनन्देन तत्र शक्तौ गौरवात् इति। अत्र जातिव्यक्तिविषये जातिः पदार्थः इति मीमांसकानां मतं। शब्दानां जातौ शक्तिः, शब्दानां जातौ शक्तिः इति मीमांसकाः। कुतः? लाघवात्। व्यक्तीनाम् आनन्द्यात् व्यक्तौ शक्तिस्वीकारे शक्तीनामपि आनन्द्यापत्तिः इति। गौः इत्यादि व्यक्तयः, तेषाम् आनन्द्यात् तत्र शक्तिस्वीकारे गवाम् आनन्द्यात् तत्र शक्तेरपि आनन्द्यत्व आपत्तिः। गोत्वादिरूप जातौ शक्तिस्वीकारे तु गोत्वस्य अथवा जातेः एकत्वात् एक एव शक्तिः, शक्तेः आनन्द्यं नास्ति इति लाघवम् इति तेषाम् अभिप्रायः। तत्र च जातिशब्देन प्रवृत्तिनिमित्तस्य एव ग्रहणं। जातिशब्देन न केवलं जातेः ग्रहणम् अपि तु प्रवृत्तिनिमित्तस्य, प्रवृत्तिनिमित्त जातिगुणक्रिया यदृच्छा अथवा जातिगुणक्रिया संज्ञा, संज्ञाशब्दानामेव यदृच्छा संज्ञात्वं। तथा च जातिगुणक्रिया यदृच्छाशब्दानाम् अथवा संज्ञाशब्दानां सर्वेषां ग्रहणं प्रवृत्तिनिमित्तत्व स्वीकारात्। अत्र मीमांसकाः शब्दानां जातौ शक्तिर्लाघवात् व्यक्तीनाम् आनन्देन तत्र शक्तौ गौरवात् इति। न गृहीतविशेषण बुद्धिर्विशेष्य उपजायते। अगृहीतविशेषण बुद्धिः विशेष्ये न उपजायते इति। अगृहीतविशेषण शक्तिः विशेषणज्ञानं विना बुद्धिः विशेष्ये न
उपजायते विशेष्यस्य ज्ञानं भवति विशेषणविशिष्टः भवति विशेषः विशेषणविशिष्टः भवति विशेषः तथा च विशेषणज्ञानं विना विशेषणवैशिष्ट्यज्ञानं न भवति विशेषणवैशिष्ट्यज्ञानाभावात् विशेषज्ञानमपि न भवति एवं च जातिविशिष्ट व्यक्तौ संकेतग्रह अभावे शक्तिग्रह अभावे जातिविशिष्ट व्यक्तौ शक्तिग्रह अभावे केवल जातौ शक्तिग्रहः इति कथं वक्तुं शक्यते इति चेत् अनेन वाक्येन न गृहीतविशेषणा बुद्धिः विशेष्य उपजायते इत्यनेन एवमुच्यते विशेषणे जातौ शक्तिः विशेष्ये व्यक्तौ तु लक्षणा इति तथा च विशेषणविशिष्टत्वं भवति विशेषणविशिष्टत्वं विना विशेष्ये बुद्धिः न उपजायते इत्युक्तं तथा च विशेष्यस्य विशेषणस्य च ज्ञानम् आवश्यकं विशेषणविशिष्टस्य ज्ञानम् आवश्यकं जातौ शक्तिः इति स्वीकारे तत् कथं सिद्ध्यति इति चेत् अत्र विशेषणं जातिः विशेष्यं व्यक्तिः तत्र विशेषणे जातौ शक्तिः विशेष्ये व्यक्तौ लक्षणा तथा च जातिविशिष्टः व्यक्तिः इति सिद्ध्यति पूर्वोक्त न्यायेन दोषोऽपि न भवति इति तेषाम् अभिप्रायः न गृहीतविशेषणा बुद्धिः विशेष्य उपजायते इति न्यायस्य विशेषणे शक्तिः विशेष्ये लक्षणे इति तात्पर्यात् किञ्च एकस्यां व्यक्तौ शक्त्युपदेशे व्यक्त्यन्तरे तदभावेन तद्बोध अप्रसङ्गात् न केवलं गौरवलाघव विचारः अपि तु व्यक्तौ शक्तिः इति स्वीकारे एकस्मिन् गोव्यक्तौ शक्तिः स्वीक्रियते तेन इतरस्य व्यक्तेः बोधो न जायते जातिशक्तिस्वीकारे तु जातिः सर्वेषु व्यक्तिषु वर्तते इत्यतः तत्र लाघवं वर्तते व्यक्तौ शक्तिः इति स्वीकारे तु एकस्मिन् व्यक्तौ शक्तिः स्वीकृतः तेन च तस्य व्यक्तेरेव ग्रहणं भवति इतरस्य व्यक्तेः तु ग्रहणं न भवति तथा च सर्वेषु व्यक्तिषु प्रत्येकं शक्तिः स्वीकर्तव्या तदेव आनन्द्यापत्तिः इत्यनेन पूर्वम् उक्तम् एवं तर्हि एकस्मिन् व्यक्तौ शक्तिस्वीकारेण अन्यस्मिन्नपि व्यक्तौ बोधः जायते इति चेत् बोधोऽस्तु इति चेत् एकस्मिन्नेव व्यक्तौ शक्तिः गृह्यते तया च शक्त्या इतरस्यापि अन्येषामपि बोधः जायते इति यदि उच्यते तर्हि व्यभिचारः कीदृशः व्यभिचारः कारणं विना कार्यत्वापत्तिः नाम तत्र व्यभिचारः कारणं शक्तिग्रहणं कारणं बोधः कार्यं शक्तिग्रहणं विना कारणं विना बोधः जायते तर्हि एकस्मिन्नेव शक्तिग्रहः इतरेषु बोधः जायते तर्हि शक्तिं विना बोधः जायते तथा च कारणं विना कार्यं जायते इति व्यभिचारः अतोऽपि हेतोः जातौ शक्तिः स्वीक्रियते इति मीमांसकाः इति न्यायस्य विशेषणे शक्तिः विशेष्यलक्षणे इति तात्पर्यात् किञ्च एकस्यां व्यक्तौ शक्त्युपदेशे व्यक्त्यन्तरे तदभावेन शक्त्यभावेन तद्बोध अप्रसङ्गात् व्यक्त्यन्तरस्य बोध अप्रसङ्गात् तदनन्तरम् उक्तं शक्तिं विना बोधोऽस्तु एकस्मिन् व्यक्तौ शक्तिस्वीकारे अपरस्यापि बोधोऽस्तु इति चेत् व्यभिचारः इति गामानय इत्यादौ अन्वयाद्यनुपपत्य तदाश्रय लक्षकत्वेन निर्वाहश्चेत्याहुः एवं तर्हि संशयः
जातो व्यक्तिः स्वीक्रियते। जातो व्यक्तिस्वीकारे गामानय इत्युच्यते। गोशब्देन गोत्वजातेरेव ग्रहणं जातौ शक्तिः, तथा च गोशब्देन गोत्वजातेरेव ग्रहणं। गोत्वजातेः आनयनं कर्तुं न शक्यते, गामानय इत्युच्यते। तत्र गोत्वजातेः आनयनं कर्तुं न शक्यते। अतः अन्वयानुभवत्या ताल्पर्यानुभवत्या वा कुत्र लक्षणं स्वीक्रियते? व्यक्तौ लक्षणं स्वीक्रियते। तथा च आनयनादिकं जातौ शक्तिस्वीकारेऽपि आनयनादिकं कस्यैव भवति? व्यक्तेरेव भवति इति न दोषः। तथा व्यक्तौ लक्षणं स्वीक्रियते अथवा व्यक्तेः आक्षेपः। मीमांसकानां मते व्यक्तेः आक्षेपः भवति इति। गामानय इत्यादौ अन्वयाद्यनुभवत्या तदाश्रयलक्षकत्वेन व्यक्तिग्रहणेन निर्वाहः च इत्याहुः। इत्येवं मीमांसकानां पक्षः। जातौ शक्तिस्वीकारे लाघवं वर्तते, व्यक्तौ शक्तिस्वीकारे तु शक्तेः आनन्द्यं, तत्र व्यभिचारोऽपि स्यात्। अतः जातौ शक्तिः स्वीक्रियते। जातौ शक्तौ स्वीकृतायां व्यक्तेः लक्षणया बोधः भवति गामानय इत्यादौ। तन्न इति वैयाकरणाः। जातौ शक्तिस्वीकरणं न युक्तं। तन्न गोत्वमस्तीत्यर्थे अन्वयाद्यनुभवत्याभावेन गौरस्ति इति प्रयोगे व्यक्तिभान अनापत्तेः गौः अस्ति इत्युच्यते। तत्र व्यक्तिभान अनापत्तेः व्यक्तिभान अभावापत्तेः व्यक्तेः भानं न स्यात्। जातौ शक्तिस्वीकारे गौरस्ति इति वाक्ये व्यक्तेः बोधो न स्यात्। कुतः? गौः अस्ति इत्युच्यते, जातौ शक्तिः, गोत्वम् अस्ति इति वाक्यार्थबोधः। जातौ शक्तिस्वीकारे गौरस्ति इत्यस्य गोत्वम् अस्ति इति वाक्यार्थबोधः। गोत्वमस्ति तत्र अनुपपत्तिः नास्ति, तत्र अन्वयानुपपत्तिः नास्ति। अतः गौरस्ति इत्यस्य गोत्वमस्ति इत्येव अर्थः स्वीक्रियतां, तत्र अन्वयानुपपत्तिः नास्ति। अतः जातेरेव बोधात् व्यक्तेः बोधो न स्यात्, लक्षणं न स्यात्। तत्र शक्त्यायाः बोधः तस्य अनुपपत्या एव मुख्यार्थबोधे जाते तस्य अन्वयानुपपत्या ताल्पर्यानुपपत्या वा लक्षणं स्वीक्रियते। गौः अस्ति इत्युक्ते जातेः वाच्यत्वेपि गोत्वमस्ति इति बोधस्य अङ्गीकर्तुं शक्यत्वात् तत्र अन्वयानुपपत्तिः नास्ति। अन्वयानुपपत्त्यभावात् तत्र गोः ग्रहणं न स्यात्, व्यक्तेः ग्रहणं न स्यात्, गो व्यक्तिरस्ति इति बोधो न स्यात् इति भावः। व्यक्तीनाम् आनन्द्येऽपि शक्यतावच्छेदकजातेः उपलक्षणत्वेन तदैक्यत्वेन च तादृशजात्युपलक्षितव्यक्तौ शक्तिस्वीकारेण अनन्तशक्तिकल्पना विरहेण अगौरवात्। द्वितीय तन्न इत्यत्र द्वितीयः हेतुः अगौरवात्। पूर्वोक्तं गौरवं नास्ति। मीमांसकेन यत् गौरवमुक्तं तन्नास्ति। मीमांसकेन कीदृशः गौरवम् उक्तं? जाति व्यक्तीनाम् आनन्द्यात् व्यक्तीनां शक्तिस्वीकारे व्यक्तिषु शक्तिस्वीकारे आनन्द्यापत्तिः इति। तादृश आनन्दिरापत्तिरपि नास्ति। आनन्द्यापत्त्यभावात् गौरवमपि नास्ति इत्युच्यते। यद्यपि व्यक्तीनाम् आनन्द्येऽपि
यद्यपि व्यक्तीनाम् आनन्द्यं भवति तथापि शक्यतावच्छेदकजातेः उपलक्षणत्वेन शक्यतावच्छेदकजातेः उपलक्षणत्वेन ग्रहणं भवति. शक्यतावच्छेदक व्यक्तिषु शक्ति स्वीक्रियते तव्यक्तीनाम् आनन्द्यं भवति तथापि शक्यतावच्छेदकजातेः उपलक्षणत्वेन जातेः उपलक्षणत्वं कीदृशम् इति चेत् अत्र उदाहरणम् उच्यते. काकवद देवदत्तगृहम् इत्युच्यते. तत्र काकवद देवदत्तगृहम् इत्युक्तौ मनुष्यः तत्र भाष्यकारेण उच्यते प्रेक्षापूर्वकारी भवति मनुष्यः. सः च तत्र काकस्य सर्वदा तत्र भावः न स्यात् इति मत्वा तत्र वेदिकां वा अन्यद् वा निश्चलपदार्थं जानाति. तेन च काकस्य उड्डयनेपि तत्र किं वर्तते देवदत्तगृहस्य ज्ञानं वर्तते. तथा च देवदत्तगृहं ज्ञाप्य देवदत्तगृहं बोधयित्वा काकः गच्छति. तादृशः उपलक्षणम् इत्युच्यते. देवदत्तगृहं बोधयित्वा काकः गतः. तद्वत् अत्रापि व्यक्तिं बोधयित्वा सर्वान् व्यक्तीन् बोधयित्वा जातिः आपयाति. जातिः ततो गच्छति. अत्र उच्यते जातेः उपलक्षणत्वे जातिः स्वाश्रयाणां सकलव्यक्तीनां शक्तिग्रह विषयकत्वं सम्पाद्य स्वयं शक्तिग्रह अविषयको भवति इति. जातिः स्वयं शक्तिग्रह अविषयो भवति. किं कृत्वा सर्वेषां व्यक्तीनां शक्तिग्रहं बोधयित्वा सकल व्यक्तीनां शक्तिग्रह विषयत्वं सम्पाद्य सकल व्यक्तीनां शक्तिग्रहे विषयत्वं सम्पाद्य स्वयं शक्तिग्रहः नास्ति इति शक्तिग्रहात् निवर्तते. एवं च जातेः तथा च जातेः शक्यतावच्छेदकत्वस्वीकारेण तस्य च एकत्वात् शक्यतावच्छेदकस्य जातेः च एकत्वात् तथा च व्यक्तीनाम् आनन्द्येपि तत्र शक्यतावच्छेदकत्वेन जातिः स्वीक्रियते. तथा च जातेः एकत्वं जातेः एकत्वेन च तादृशजात्युपलक्षितव्यक्तौ तादृशजात्युपलक्षितव्यक्तावेव शक्तिः. न केवलं व्यक्तौ शक्तिः तादृशजात्युपलक्षितव्यक्तावेव शक्तिः इति. आनन्द्यं नास्ति. आनन्द्याभावात् गौरवमपि नास्ति इति. लक्ष्यतावच्छेदकतीरत्वादिवत् शक्यतावच्छेदकस्य अवाच्यत्वे दोषाभावात्. यदि जातिः शक्यतावच्छेदकः स्यात् तत्र गोत्वादि जातिष्वेव शक्तिः स्यात् न तु व्यक्तिषु शक्तिः स्यात् इति संशयः जायते. शक्यतावच्छेदकस्य जातेः शक्यतावच्छेदकत्वं जातिः इत्युच्यते. तर्हि शक्तिः कुत्रैव स्यात् जातावेव स्यात् इति पूर्वपक्षः इति संशयः. तत्र उच्यते लक्ष्यतावच्छेदकतीरत्वादिवत् गङ्गायां घोषः इत्यादौ शक्त्या प्रवाहः अर्थः. तत्र घोषाद्यनुपपत्य गङ्गातीरे शक्तिः गङ्गातीरे लक्षणा स्वीक्रियते. तथा च तत्र गङ्गातीरे लक्षणा स्वीक्रियते न तु तीरत्वे लक्षणा स्वीक्रियते. गङ्गातीरे एव लक्षणा स्वीक्रियते. तथापि लक्ष्यतावच्छेदकत्वं कुत्रैव तीरत्वे एव. यद्यपि तीरे लक्षणा स्वीक्रियते तथापि तीरः न लक्ष्यतावच्छेदकं. लक्ष्यतावच्छेदकत्वं कस्यैव
तीरत्वस्यैव तद्वदत्रापि गोत्वादिकं जातिः लक्ष्यतावच्छेदकः धर्मः भवति लक्ष्यतावच्छेदकः भवति तदर्थं जातौ लक्षणस्वीकार तदर्थं जातौ शक्तिस्वीकारः न आवश्यकः इति जातेः लक्ष्यतावच्छेदकत्वसम्पादनाय शक्यतावच्छेदकत्वसम्बन्धनाय जातेः शक्यतावच्छेदकत्वसम्बन्धाय जातौ शक्तिस्वीकारः न आवश्यकः इति अवाच्यत्वे दोषाभावात् न अगृहीत इति न्यायस्य विशेषणविशिष्टविशेष्यबोधे तात्पर्येऽपि त्वदुक्ततात्पर्ये मानाभावात् नागृहीतशक्तिस्य इति पूर्वमुक्तं तत्र च विशेषणस्य ज्ञानं विना विशेषणविशिष्टस्य व्यक्तेः ज्ञानं भवति इत्येतादृशः अर्थः उपपन्न एव तथापि त्वया उक्तः अर्थः मीमांसकेन उक्तः अर्थः कीदृशः अर्थः विशेषणे शक्तिः विशेषे लक्षणा इत्येवं रूपार्थे तात्पर्यं नास्ति तेन न्यायेन विशेषणे शक्तिः विशेषे लक्षणा इत्येवं रूपार्थः न सिद्ध्यति इति न गृहीत इति न्यायस्य विशेषणविशिष्टविशेष्यबोधे विशेषणविशिष्टविशेष्यबोधे तात्पर्येऽपि तत्र तात्पर्यम् अस्त्येव तदस्माभिरपि अङ्गीक्रियते किम् अङ्गीक्रियते विशेषणविशिष्टविशेष्यः इति तादृशविशेषः अर्थः इति स्वीकारे इति अङ्गीक्रियते एव तत्र नास्ति संशयः तथापि कीदृशः अर्थः तादृश अर्थसिद्ध्यर्थं किं न अङ्गीक्रियते विशेषणे शक्तिः विशेषे लक्षणा इति यद् मीमांसकेन उक्तं तत्तु न अङ्गीक्रियते तादृश अर्थे तत्र तात्पर्यं नास्ति इति भावः तात्पर्येऽपि त्वदुक्त अर्थतात्पर्ये मानाभावात् त्वदुक्त अर्थतात्पर्यं कीदृशः विशेषणे शक्तिः विशेषे लक्षणा इति मानाभावात् जातेः उपलक्षकत्वेन तदाश्रय सकलव्यक्तिबोधेन जातेः उपलक्षणत्वम् इत्युक्तं जातेः उपलक्षणत्वात् सकलव्यक्तिषु तादृशः जातिः वर्तते सकलगोषु गोत्वजातिः वर्तते इत्यतः जातेरुपलक्षकत्वेन तदाश्रयस्य जात्याश्रयस्य सकलव्यक्तिबोधेन सकलव्यक्तीनां बोधात् व्यक्त्यन्तरबोध अप्रसङ्गभङ्गश्च मीमांसकैः उक्तम् एकस्मिन् व्यक्तौ शक्तिग्रहे इतरस्मिन् व्यक्तौ व्यक्तिः पदार्थः इति पक्षे एकस्मिन् व्यक्तौ शक्तिग्रहे अन्यस्य व्यक्तेः बोधो न स्यात् इति तद् न युक्तम् इत्युच्यते उपलक्षकत्वस्वीकारे एकस्मिन् व्यक्तौ तत्र शक्यतावच्छेदकत्वं जातिः तस्य सर्वेषु व्यक्तिषु तुल्यं वर्तमानत्वात् एकस्य व्यक्तेः बोधेन तत्र शक्तिग्रहणेन इतरस्य व्यक्तेः बोधो न स्यात् इत्यादिरीत्या आशङ्कैव नास्ति अन्यत्र व्यक्तौ बोधो न स्यात् इति आपत्तिरपि नास्ति तस्य आपत्तेः भङ्गः इति व्यक्त्यन्तर बोध अप्रसङ्ग आपत्तेः व्यक्त्यन्तरे बोधः भवति अतः व्यक्त्यन्तरे बोध अप्रसङ्गः तद् नास्ति अप्रसङ्गभङ्गः भङ्गश्च तदा आनन्द्येभिः भावानां एकं कृत्वोपलक्षणं शब्दसुकरसम्बन्धो न च व्यभिचरिष्यति इति आनन्द्येभिः भावानां एकं कृत्वोपलक्षणं शब्दः सुकरसम्बन्धो न च व्यभिचरिष्यति भावानां
भावानां पदार्थानाम् आनन्द्येऽपि गवादीनां भावानां पदार्थानाम् आनन्द्येऽपि व्यक्तीनाम् आनन्द्येऽपि एकम् उपलक्षणं कृत्वा एकं शक्यतावच्छेदकम् एकम् उपलक्षणं कृत्वा शब्दः सुकरसम्बन्धः सम्बन्धशब्दस्य अत्र शक्तिज्ञानम् अर्थः अतः शब्दस्य शक्तिज्ञानं सुकरमेव भवति भङ्गं विना भवति शब्दसुकरसम्बन्धो न च व्यभिचरिष्यति व्यभिचारोऽपि नास्ति कीदृश व्यभिचारः शक्तिं विना शब्दबोधः इति व्यभिचारः कारणाभावे कार्यं जायते इति व्यभिचारोऽपि नास्ति न व्यभिचरिष्यति तथा च भावानां पदार्थानां गवादिपदार्थानां व्यक्तीनाम् आनन्द्येऽपि शक्यतावच्छेदकत्वरूपम् एकम् उपलक्षणं कृत्वा शब्दः सुकरसम्बन्धः भवति शब्दार्थयोः शक्तिः तत्र सिद्ध्यति शक्तिः गौरवं विना सिद्ध्यति सुकरसम्बन्धः गौरवं विना क्लेशं विना शक्तिः सिद्ध्यति व्यभिचारोऽपि नास्ति इति वाक्यवदीये उक्तम् अथ एवं व्यक्तिः पदार्थः इति वैयाकरणैः स्वीकृतं वर्तते व्यक्तिषु शक्तिः स्वीक्रियते न तु व्यक्तौ शक्तिः स्वीक्रियते न तु जातौ इति अनन्तरमुच्यते युक्तं हि एतदेव युक्तम् एतद् युक्तं हि एतद् युक्तं खलु एतदेव युक्तं कुतः किं युक्तं व्यक्तौ शक्तिः स्वीक्रियते इत्येतदेव युक्तं शक्तिग्रहं व्याकरणोपमानकोशाप्तवाक्याद् व्यवहारतश्च वाक्यस्य शेषाद् विवृतेर्वदन्ति सान्निध्यत सिद्धपदस्य वृत्ताः इत्येतेषु शक्तिग्राहकशिरोमणिर्व्यवहारो व्यक्तावेव शक्तिं ग्राहयति गवादिपदेन लोके व्यक्तेरेव बोधात् पूर्वं पठितं भवति सम्यक् व्याख्यातं च भवति तदानीं तदापि सामान्येन उच्यते व्याकरणम् उपमानं कोश आप्तवाक्यं व्यवहारः वाक्यस्य शेषाद् विवृतेः अन्य सिद्धपदस्य सान्निध्यतः इत्येवं रीत्या किं जायते शक्तिग्रहः जायते पदार्थेषु शक्तिः जायते तत्र व्याकरणेन शक्तिः जायते लकर्मणि च भावे च कर्मकेभ्यः इत्युच्यते तथा च भवति इत्यादौ ति प्रत्ययस्य कर्तरि शक्तिः भूयते अनुभूयते इत्यादौ ते इति प्रत्ययस्य कर्मणि शक्तिः इत्यादि व्याकरणात् शक्तिग्रहं भवति उपमानं गोसदृशो गवयः इत्युच्यते तत्र उपमानं सादृश्यं सादृश्यात् यस्य गवयज्ञानं नास्ति गोसदृशो गवयः इत्युक्तौ तस्य गवयज्ञानं जायते सम्यक् विवरणं कृतम् अतः मया केवलम् उच्यते एव उपमान कोशः वर्तते अमरकोशादयः अमरानर्जरादेव त्रिदशाः त्रिदिवालयाः इत्युच्यते एवञ्च एते शब्दाः देवपर्यायाः इति बोधः जायते आप्तवाक्यात् आप्तः अत्र ऋषीणां वाक्यम् आप्तवाक्यं पाणिनेः वाक्यमेव गृह्यताम् वृद्धिरादै च इत्युच्यते वृद्धिरादै च इति पाणिनेः सूत्रात् आकार इकार उकाराः वृद्धिशब्दस्य अर्थः तत्र शक्तिः वृद्धिशब्दस्य आकार इकार उकारादिषु शक्तिः इति शक्तिग्रहं भवति कोशाप्तवाक्यात् व्यवहारतः व्यवहारः वृद्धव्यवहारः अस्माभिरुक्तं वृद्धव्यवहारः तत्र प्रयोजकवृद्धः भवति प्रयोज्यवृद्धोऽपि भवति प्रयोजकः प्रेरकः यः कर्म करोति सः प्रयोज्यः
तथा च प्रयोजकवृद्धेन गामानय इत्युच्यते प्रयोज्यवृद्धः गाम् आनयति तेन अनन्तरं गां वधान इत्युच्यते अश्वमानय इति उच्यते तदानीं तादृशप्रयोगात् वृद्धानां व्यवहारात् तत्र तत्तदानेन बन्धनादि दर्शनात् च बालस्य शक्तिग्रहः भवति गौः इति शब्दस्य सास्नालाङ्गूलादिमति शक्तिः इत्यादिरीत्या वृद्धव्यवहारात् शक्तिग्रहः भवति वाक्यस्य शेषः यवशब्दः आर्याणां मध्ये दीर्घशोके प्रसिद्धः म्लेच्छानां तु प्रियङ्गौ प्रसिद्धः इत्युक्तं तत्र वेदे यागादौ कस्य ग्रहणम् इति चेत् आर्यप्रसिद्धेः बलवत्वात् दीर्घशोकस्य ग्रहणमित्युक्तं तत्र कारणम् उक्तं वाक्यस्य शेषात् इति यदा अन्ये ओषधयः म्लायन्ते तदानीं एते मोदमानाः तिष्ठन्ति इति अपरं वाक्यं तत्र यदा सर्वे ओषधयः ग्लायन्ति तदानीं एते मोदमानाः तिष्ठन्ति तेन वाक्य अत्र एते इत्यनेन दीर्घशोकस्य ग्रहणं अनेन वाक्येन अन्यस्य वाक्यस्य सत्वात् यवशब्देन दीर्घशोकानामेव ग्रहणं विवृतेः पचति इत्यस्य पाकं करोति इति विवरणं क्रियते तेन विवरणेन सान्निध्यतः सिद्धपदस्य सान्निध्यतः सहकारतरौ पिकः कूजति इत्युच्यते तत्र सहकारतरु आम्रवृक्षः प्रसिद्धस्य तस्य सत्वात् तस्य शब्दस्य सत्वात् पिकशब्दस्य कोकिल इति अर्थः अत्र एवम् उच्यते कोकिलशब्दोऽपि प्रसिद्ध एव अतः किमर्थम् एवम् उच्यते इति मम ज्ञानं नास्ति इत्येतेषु शक्तिग्राहकशिरोमणिर्व्यवहारो व्यक्तावेव शक्तिं ग्राहयति एतेषु मध्ये शक्तिग्राहकशिरोमणिः व्यवहारः इत्युच्यते वृद्धव्यवहारः इत्युच्यते कुतः लोके बालानां वृद्धव्यवहारादेव शक्तिग्रहणं भवति इत्यतः वृद्धव्यवहारः शक्तिग्राहकशिरोमणिः इत्युच्यते इत्येतेषु शक्तिग्राहकशिरोमणिर्व्यवहारो व्यक्तावेव शक्तिं ग्राहयति तेषां बालानां गोव्यक्तौ एव शक्तिः सास्नालाङ्गूलादिमति पदार्थे एव शक्तिः न तु गोत्वजाते शक्तिः लोकानां सर्वदापि व्यक्तौ शक्तिः न तु जातौ शक्तिः इति व्यक्तावेव शक्तिं ग्राहयति गवादिपदेन लोके व्यक्तेरेव बोधात् गौः इत्युक्तौ लोके साधारणानां जनानां गोव्यक्तेरेव बोधः सास्नालाङ्गूलादिमत पदार्थस्यैव बोधः अतः व्यक्तौ शक्तिः स्वीक्रियते यदि यदुक्तं तदेव युक्तं एतदेव युक्तम् इति व्यक्तेरेव बोधात् वस्तुतस्तु न हि आकृतिपदार्थकस्य द्रव्यन्नपदार्थः इति स्वरूपसूत्रभाष्यात् विशिष्टमेव वाच्यं तथैव अनुभवात् अनुभवसिद्धस्य अपलाभ अनर्हत्वाच्च वस्तुतस्तु वैयाकरणानां जातिविशिष्ट व्यक्तिः अथवा व्यक्तिविशिष्ट जातिः तथा वैयाकरणानां मध्ये एव जातिवादिनः व्यक्तिवादिनः च सन्ति इत्युक्तं तथा च ये जातिवादिनः तेषां व्यक्तिविशिष्ट जातौ शक्तिः ये तु व्यक्तिवादिनः तेषां तु जातिविशिष्ट व्यक्तौ शक्तिः इति वक्तव्यम् इत्येव प्रतिपाद्यते
वस्तुतस्तु न हि आकृतिपदार्थकस्य आकृतिः पदार्थः यस्य तस्य आकृतिपदार्थकस्य ये आकृतिः जातिः पदार्थं मन्यन्ते तेषां द्रव्यं न पदार्थः इति न द्रव्यं न पदार्थः इति न ये जातिवादिनः भवन्ति तेषां द्रव्यं न पदार्थः इति न वक्तव्यं तेषां द्रव्यमपि पदार्थं भवत्येव इत्यर्थः न हि आकृतिपदार्थकस्य आकृतिः पदार्थः यस्य सः तस्य आकृतिपदार्थकस्य ये आकृतिं जातिं पदार्थं मन्यन्ते तेषां द्रव्यं न पदार्थ इति न द्रव्यं पदार्थं न द्रव्यं पदार्थं भवत्येव तथा च ये जातिवादिनः तेषां द्रव्यमपि पदार्थं भवति कथं द्रव्यं जातिः च इति चेत् तेषां व्यक्तिविशिष्टः द्रव्यविशिष्टः जातिः पदार्थः अनन्तरं व्यक्तिवादिनां मतेपि व्यक्तिवादिनां मतेपि जातिविशिष्टः व्यक्तिः पदार्थः इति उभयोः उभयं पदार्थः इत्युक्तं भाष्यकारेण उभयोरपि उभयं पदार्थः जातिवादिनः उभयं पदार्थः व्यक्तिवादिनः अपि उभयं पदार्थः इति वैयाकरणानां मते जातिपदार्थः इति स्वीकारे व्यक्तिपदार्थः इति स्वीकारेपि नास्ति दोषः कारणम् उभयोः पदार्थत्वात् वस्तुतस्तु न हि आकृतिपदार्थकस्य द्रव्यन्न पदार्थः इति स्वरूपसूत्रभाष्यात् विशिष्टमेव वाच्यं जातिविशिष्ट द्रव्यम् अथवा द्रव्यविशिष्ट जातिः तथैव अनुभवात् लोके तथैव अनुभवात् गोत्वविशेषणत्वं विना गौः नास्ति गोत्वविशिष्ट एव भवति गौः अत उच्यते लोके तथैव बोधात् इति अनुभवसिद्धस्य अपलाभ अनर्हत्वात् अनुभवसिद्धस्य अपलाभः न युक्तः यद् अनुभवेन सिद्धं तद् नास्ति तद् नैवम् इति वचने युक्तिः नास्ति इति वक्तुं न शक्यते इति एवं सामान्येन जातिः वा व्यक्तिः वा पदार्थः इति अत्र विचारकृतः तत्र वैयाकरणानां मते जातिः वास्तु पदार्थः व्यक्तिः वास्तु पदार्थः उभयथापि नास्ति दोषः इति च उक्तम् तदनन्तरं लिङ्गं संख्या इत्यादयः प्रातिपदिकार्थ एव इति प्रतिपादयितुम् आरभ्यते लिङ्ग संख्या कारकम् इत्यादीनां प्रातिपदिकार्थत्वमेव इति प्रतिपादयितुम् आरभ्यते लिङ्गमपि नामार्थः प्रत्ययानां द्योतकत्वात् अन्यथा वाक् उपानदादिशब्देभ्यः इयं तव वाक् इति स्त्रीत्वबोध अनापत्तेः अयमिति व्यवहारविषयत्वं पुंस्त्वम् इयमिति व्यवहारविषयत्वं स्त्रीत्वम् इदमिति व्यवहारविषयत्वं क्लीबत्वम् इति विलक्षणं शास्त्रीयं स्त्रीपुं नपुंसकत्वम् अतएव खट्वादिशब्दवाच्यस्य स्तनकेशादिमत्व रूप लौकिकस्त्रीत्व अभावेपि तद्वाचकात् ताबादि प्रत्ययः अनेन भागेन लिङ्गं नामार्थः लिङ्गं प्रातिपदिकार्थः इति प्रतिपाद्यते लिङ्गमपि नामार्थः भवति लिङ्गमपि प्रातिपदिकार्थः भवति प्रत्ययानां स्त्रीप्रत्ययानां द्योतकत्वात् स्त्रीप्रत्ययाः प्रातिपदिकगतं स्त्रीत्वमेव द्योतयति प्रातिपदिकगतं नामगतं स्त्रीत्वमेव स्त्रीत्वं द्योतयति तावादि प्रत्ययः अतएव अजाद्यतष्टाप् इति सूत्रमुच्यते
तस्य को अर्थः अजादीनाम् अकारान्तस्य च वाच्यं यत् स्त्रीत्वं तद्योत्ये टाप् स्यात् इति अकारादीनाम् अकारान्तानाम् अजादीनां च वाच्यं तथा च शब्दवाच्यं भवति प्रातिपदिकवाच्यं भवति स्त्रीत्वम् एवं प्रातिपदिकवाच्यस्य स्त्रीत्वस्य द्योतनार्थं टापादयः प्रत्ययः प्रयोज्यते तथा च प्रत्ययानां द्योतकत्वमेव वाचकत्वं तु प्रातिपदिकस्यैव नाम्नः एवेति अन्यथा वाग् उपानदादि शब्देभ्यः इयं तव वाग् इति स्त्रीत्वबोधक अनापत्तेः वाग् उपानद इत्यादि शब्दानां स्त्रीत्वम् अतः इयं तव वाक् इत्युच्यते न तु अयं तव वाक् इति इयं तव वाक् तत्र इयं शब्दप्रयोगात् इयं तव वाक् इति व्यवहारात् इयं तव वाक् इति व्यवहारात् वाग् इत्यादि शब्दानां किं वर्तते शब्दस्यैव प्रातिपदिकस्यैव किं वर्तते स्त्रीलिङ्गत्वं वर्तते लिङ्गवाचकत्वं वर्तते इति सिद्ध्यति तत् कथं सिद्ध्यति इयं तव वाग् इत्युच्यते तेन च वाग् इति शब्दः स्त्रीलिङ्गः इति कथं ज्ञायते इति चेत् तत्र उच्यते अयम् इति व्यवहारविषयत्वं पुंस्त्वम् अयम् इदम् इति प्रकृतिः तत्र पुल्लिङ्गे अयम् इति प्रयोगः अयम् इति व्यवहारविषयत्वं पुंस्त्वम् अयम् इति व्यवहारविषयत्वं यत्र यस्य वा वर्तते तस्य पुंस्त्वं वर्तते तस्य शब्दस्य पुंस्त्वं वर्तते यः अयं शब्देन व्यवहारविषयः भवति तत्र पुंस्त्वं वर्तते अयं पुमान् अयं मेषः इत्यादि रीत्या यत्र पुंस्त्वं वर्तते तत्र अयं शब्देन व्यवहारः तद्वत् इयं शब्देन यत्र व्यवहारः तत्र स्त्रीत्वम् इत्युच्यते इयम् इति व्यवहारविषयत्वं स्त्रीत्वम् इयम् इति व्यवहारविषयत्वं स्त्रीत्वम् इयम् इत्यनेन यत्र व्यवहारः तत्र स्त्रीत्वम् अत एव अत्र इयं तव वाक् इत्युक्तत्वात् वाक्शब्दस्य स्त्रीत्वम् इत्युच्यते स्त्रीत्वम् इदम् इति व्यवहारविषयत्वं क्लीबत्वं नपुंसकत्वम् इति यत्र तु इदम् इति शब्देन व्यवहार इदं तव पुस्तकम् इत्यादि रीत्या इदं शब्देन यत्र व्यवहारः क्रियते तत्र नपुंसकत्वम् इति विवेकः इत्यादि रीत्या विलक्षणं शास्त्रीयं स्त्रीपुं नपुंसकत्वं शास्त्रीयं व्याकरणशास्त्रप्रसिद्धं स्त्रीपुं नपुंसकत्वं स्त्रीत्वं पुंस्त्वं नपुंसकत्वं च एतादृशरीत्या शास्त्रीयमेव न तु लौकिक स्त्रीपुंस्त्वादिवत् इति इयमिति इयम् अयम् इदम् इत्यादि शब्दैः व्यवहारादेव पुंस्त्वं स्त्रीत्वं नपुंसकत्वम् इत्यादीनां व्यवहारः भवति शास्त्रे शास्त्रीयं स्त्रीत्वा पुंस्त्वा नपुंसकत्वादिकं न लौकिक स्त्रीत्वादिवत् इत्युच्यते लोके च यस्य स्त्रीत्वं वर्तते तत्र स्त्रीत्वस्य न तु लौकिक अत एव उच्यते खट्वा इदम् इति व्यवहारविषयत्वं क्लीबत्वम् इति विलक्षणम् इत्यस्य लोकतः विलक्षणं लोकतः यथा स्त्रीत्वव्यवहारः पुंस्त्वव्यवहारः नपुंसकत्वव्यवहारश्च ततो विलक्षणं भवति ततो भिन्नं भवति शास्त्रीयं स्त्रीपुं नपुंसकत्वम् अत एव खट्वादि शब्दवाच्यस्य स्तनकेशादिमत्वरूप लौकिकस्त्रीत्व अभावेपि तद्वाचक खट्वा तद्वाचकात् टाबादि प्रत्ययः अत एव विलक्षणत्वादेव लौकिक स्त्रीपुंभावात् शास्त्रीयस्य स्त्रीपुंभावादीनां
विलक्षणत्वादेव भिन्नत्वादेव खट्वादिशब्दवाच्यस्य खट्वशब्दवाच्यः खट्वारूपपदार्थः तस्मात् पदार्थात् स्त्रियाम् अजाद्यतष्टाप इति सूत्रेण टाप् प्रत्यये खट्वा इति रूपं भवति। खट्वायाः लौकिकं स्त्रीत्वं नास्ति इत्युच्यते। स्तनकेशादिमत्वरूप लौकिकस्त्रीत्व अभावेपि स्तनकेशादिमत्नारी लोमश पुरुषस्मृतः इत्याद्युक्तरीत्या खट्वादीनां किं नास्ति स्त्रीत्वं नास्ति तथा च लौकिकं स्त्रीत्वं नास्ति। तथापि खट्वाशब्दस्य शास्त्रीयं स्त्रीत्वं मत्वा तत्र स्त्रीलिङ्गे टाप् प्रत्ययः प्रयुज्यते इति। एवं च शास्त्रेण लिङ्गानुशासनम् अस्माकं वर्तते। तत्र लिङ्गानुशासनेन केषां शब्दानां स्त्रीत्वं बोधितं तेषां स्त्रीत्वं, तेषां पुंस्त्वं बोधितं तेषां पुंस्त्वम् इत्यादिकं सिद्ध्यति न तु लौकिकदृष्ट्या इति। अत एव खट्वादिशब्दवाच्यस्य स्तनकेशादिमत्वरूप लौकिकस्त्रीत्वाभावेपि तद्वाचकात् खट्वादिवाचकात् टापादिप्रत्ययाः भवन्ति। खट्वा इति आकारान्तं रूपं च सिद्ध्यति इति। एवं तत्र अन्यत् प्रमाणं वर्तते नपुंसकस्य छलजः इति सूत्रं। नपुंसकस्य छलजः तस्य अर्थः क्लेबं यददन्तं छलन्तं यत् तस्मात् नपुंसकात् इत्यर्थः। तत्र च छलन्तत्वं क्लीबत्वं छलन्तस्य आवश्यकता नास्ति, क्लीबत्वं शब्दवाच्यम् इत्येव अर्थस्य प्रतीतिः। छलन्तं यद् क्लीबम् इत्युक्तत्वात् तादृशस्य छलन्तत्वरूप शब्दस्यैव क्लीबत्वं तत्र स्त्रीप्रत्यादिक तत्र स्त्रीत्वबोधनाय अन्यत् न आवश्यकम् इति इत्यादि सूत्राण्यपि तत्र प्रमाणं भवति इति। अन्यानि सूत्राण्यपि तत्र वर्तन्ते। एवं लिङ्गस्य प्रातिपदिकार्थत्वम् उक्त्वा अथवा नामार्थत्वम् उक्त्वा संख्यायापि नामार्थत्वम् उच्यते। संख्यापि नामार्थः विभक्तीनां द्योतकत्वात् संख्यापि नामार्थः एकः इत्युच्यते, द्वौ इत्युच्यते, बहवः इत्युच्यते, तत्र सर्वत्रापि चत्वारि इत्युच्यते। तत्र सर्वत्रापि संख्या नाम्नः अर्थ एव प्रातिपदिकस्य अर्थ एव। तथा च तत्र प्रत्ययः विभक्तिः अस्ति, विभक्तिप्रत्ययः अस्ति, तस्य किं प्रयोजनम् इति चेत् विभक्ति यदि संख्यापि प्रातिपदिकार्थः तर्हि विभक्तीनां किं प्रयोजकत्वम् इति चेत् तत्रापि लिङ्गविषये एव द्योतकत्वमेव विभक्तीनां विभक्तिप्रत्ययानाम् एकत्व द्वित्वादि द्योतकत्वमेव। एवं च तत्र इदमपि वक्तव्यं यदि संख्याप्रातिपदिकार्थः तर्हि द्वेकयोर्द्विवचने एकवचने बहुषु बहुवचनम् इत्यादि सूत्राणां किं प्रयोजनम् इति चेत् पूर्वोक्तरीत्या द्योतकत्वेन तेषां प्रयोजनत्वं वर्तते इति तेषां वैयर्थ्यं नास्ति। यदि संख्या प्रातिपदिकार्थः तर्हि द्वेकयोर्द्विवचने एकवचने द्वित्वा एकत्वयोः विवक्षायां क्रमेण द्विवचनम् एकवचनं च भवति। द्वित्व एकत्वयोः विवक्षायां तथा च अस्माकं बुद्धिः जायेत द्वित्वबोधकत्वं द्विवचनस्य एकत्वबोधकत्वम् एकवचनस्य इति। तद्वत् बहुषु बहुवचनं बहुषु बहुवचनम् इत्युक्तेपि बहूनां वाच्यत्वे बहुवचनं भवति इत्यर्थः। तत्र तस्य तयोः सूत्रयोः किं प्रयोजनम् इति चेत् द्योतकत्वमेव उच्यते। द्वयोः
द्योतकत्वे द्योतनम् एकस्य द्योतकत्वे एकवचनं बहूनां द्योतकत्वे बहुवचनं तथा च द्योतकत्वरूप अर्थस्य तत्र विद्यमानत्वात् तयोः सूत्रयोः वैयर्थ्यं च नास्ति विभक्तिप्रत्ययानां द्योतकत्वमेव तयोः सूत्रयोः वैयर्थ्यं च नास्ति अतः संख्यापि प्रातिपदिकार्थः अथवा नामार्थः संख्यापि नामार्थः विभक्तीनां द्योतकत्वात् अतएव आदिर्निटुडवः इति सूत्रे आदिरिति बहुत्वे एकवचनम् आदिर्निटुडवः प्रत्ययादिभूताः निटुड इत्यादयः इत्संज्ञाः स्युः तत्र आदिः इत्येव उच्यते आदिः इत्येव उच्यते सूत्रार्थे आदिभूताः इति वर्तते अपि तु सूत्रे आदिः निटुडवः निटुडवः इति बहवः आदिः इति एकः यदि बहुवचनं बहुत्वस्य वाचकं तर्हि बहुवचनं बहुत्वस्य वाचकं तर्हि अत्र निटुडव निटुड इत्यादीनां बहुत्वात् ये आदिः इति एकवचनम् अनुपपन्नं स्यात् जस् प्रत्ययं विना बहुवचनप्रत्ययः जस् प्रथमा बहुवचनं तत्र जस् प्रत्ययं विना बहुत्वस्य बोधः न स्यादेव यदि बहुषु बहुवचनं यदि बहुवचनं बहुत्वस्य वाचकः स्यात् तर्हि बहुवचनप्रत्ययं विना विभक्तिप्रत्ययं विना बहुवचनस्य बोधः न स्यादेव एवं च अत्र आदिः इति एकवचनप्रयोगः असङ्गतः स्यात् आदयः निटुडवः इति वक्तव्यं स्यात् एवं न उच्यते अतः अतोपि ज्ञायते संख्यापि किमेव प्रातिपदिकार्थ एव प्रत्ययस्य तु द्योतकत्वम् एवेति अतएव आदिर्निटुडवः इति सूत्रे आदिरिति बहुत्वे एकवचनं बहुत्वे वाच्यत्वेपि एकवचनमेव प्रयुज्यते इति वाच्यत्वे अन्वयव्यतिरेकाभ्यां जसं विना नामार्थबहुत्वप्रतीत्य अभावापत्तेः वाच्यत्वे तु बहुवचनप्रत्ययस्य बहुवचनवाच्यत्वे तु जस् इत्यादि प्रत्ययानां बहुवचनवाच्यत्वे तु संख्यावाच्यत्वे तु अन्वयव्यतिरेकाभ्यां यत्र जस् प्रत्ययः वर्तते तत्र बहुवचनं वाच्यम् इति अन्वयः यत्र तु बहुवचनत्वं नास्ति तत्र जस् प्रत्ययोऽपि नास्ति अत्र जस् प्रत्ययः अस्ति अत्र बहुवचनम् अस्ति परन्तु जस् प्रत्ययः नास्ति अत्र अन्वयव्यतिरेकः यत्र बहुषु बहुवचनम् इति उच्यते अतः यत्र बहुवचनत्वं तत्र जस् प्रत्ययः आवश्यकः यत्र जस् प्रत्ययः नास्ति तत्र बहुवचनत्वमपि न स्यात् एवमुक्तौ निटुडवः इत्यस्य बहुवचनत्वात् आदि इत्यस्यापि बहुवचनत्वम् आवश्यकं बहुवचनत्वार्थं च जस् प्रत्ययः आवश्यकः जस् प्रत्ययं विना आदिर्निटुडवः इति यदुक्तं तदसङ्गतं स्यात् अतः बोध्यते वाचकत्वं नास्ति द्योतकत्वमेव प्रत्ययानाम् एकत्व द्वित्व बहुत्वादि द्योतकत्वमेव न तु वाचकत्वम् इति